इत्यगणमद्भूतम् दिव्यशक्तिसमुद्भरः देवानामाध्यमहारमनः शान्तिम् प्रयच्छमे ॐ सज्जो जातम् प्रगच्छाम सज्जो जाताय वै नमो नमः भवे भवेनादि भवे भवोद्भवाय नमः वामदेवाय नमो नमः नमो ज्येष्ठाय नमो श्रेष्ठाय नमो वराय बलप्रबलाय मनमोहनाय महादेवाय शम्भवे च मयो भवे च नमः रुद्राय च हवे शृङ्घां पतये नमो नमः वृक्षेभ्यो हरे केशेभ्यः पशूनां पतये नमो नमो सस्मिञ्जराय यद्विषेमदेः सर्वेभ्यो सर्वदेभ्यो नमस्ते समधाय मनमोहनाय महादेवाय च शम्भवे च मयो भवे च नमः रुद्राय च भीमाय च नमो भवद्रोपदीपम् तिमिरापहारम् सर्वजनान्तरस्थम् नमामि हंसम् परमात्मरूपम् देहो देवालय प्रोक्तम् जीहो देव सनातनः सोऽहम् भाय तन्नो हंस प्रचोदयात् ॐ नमो भगवते रुद्राय भस्माभिषेकप्रियने नमः सुब्रह्मण्येश्वर भगवान् की सुब्रह्मण्येश्वर भगवान् की सुब्रह्मण्येश्वर भगवान् की नमो भगवते रुद्राय भस्माभिषेकम् समर्पयामि गमागमस्तकम् गगनादिशून्यम् जिह्रोपदीपम् तिमिरापहारम् पश्यामि ते सर्वः जनान्तरस्थम् नमामि हंसम् परमात्मरूपम् देहो देवालय प्रोक्तम् देहो देवसनातनः सद्ये केशेभ्यः पशूनाम् पतये नमो नमो तस्मिञ्जराय यद्विषीमते पदेनाम् पतये नमो नमो बभ्रोसाये विव्याधेनानाम् पतये नमो नमो फोटोलो कनिपिस्तरा हरे केशेभ्यः पशूनामभयोरात्मयोद्धाम् याकवे हस्तैषभाद्रादा भगवावः अवातः रज्ञासनस्त्वगम् सहस्राक्षाशुदेशुदेः निषेर्यतल्यानाम् काशो नशमना भवः विद्युम् धनभगवद्धनो वितल्या बाणवागमनः अनेः सन्नशेषव आभोरग्यदेयादेः तन्मेढष्ठमे अस्ते भवो वदेतुः तयोः संविस्मरस्मामयाक्ष्मया परिभय ॐ नमस्ते स्वाहाय नारदाय दृष्टवे उभाभ्यामुदते नमो बाहभ्याम् दवदन्मने परिदे तन्मने हेतिरस्मात् अवृणक्ष विश्वरः लोहितस्तवारेऽस्मिन्नदीरः ॐ नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकाराय कालाग्नि